मित्रस्य वर्णः तन्नो भवद्वर्यमा तन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि कृतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः शिक्षां व्याख्यास्यामः वर्णस्वरः मात्रामलं सामसन्धानः यो ब्रह्मवर्चसम् अथादस्संहिताया उपनिषदं व्याख्यास्यामः पंचस्वधिकरणेषु अतिलोकमधिज्यौतिषमधिविद्यमधिप्रजमध्यात्मं तामहासंहिता इत्यासक्षते अथादिलोकं पृथिवीपूर्वरूपं व्योरुत्तररूपम् आकाशसन्धिः वायुस्सन्धानम् इत्यदिलोकम् अथादिज्यौतिषम् अग्निपूर्वरूपम् आदित्यमुत्तररूपम् आपस्सन्धिः वैद्युतसन्धानम् इत्यदिज्यौतिषम् अथादिविद्यम् आचार्यपूर्वरूपम् अन्ते वायुत्तररूपम् विद्यासन्धिः प्रवचनगुं सन्धानम् इत्यदिविद्यम् अथादिप्रजम् मातापूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननगुं सन्धानम् इत्यदिप्रजम् अथाद्यात्मम् अतराहणपूर्वरूपम् उत्तराहणोत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मम् इति मामहासंहिताः य एव वेदामहासंहिता व्याख्याता वेद सन्दीयते प्रजया पशुभिः ब्रह्मवक्षसेन अन्नाद्येन सुवाक्येन लोकेन यः छन्दसां वृषभो विश्वरूपः छन्दोभ्यो समृताः सम्बभूव सहेनो वेदया शृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विसर्जनं जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरि विश्रुवं भ्रमणकोशोऽसि मे दयाभिहितः शतं मे गोमाय आवहन्ति विदन्वाना कुर्वाणा शीलमात्मनः वासागुंसि मम कामश्च अन्नपानेश सर्वदा ततो मे श्रियमावह लोमसां पशुभिः सह स्वाहा आवायन्तु ब्रह्मचारिणः स्वाहा यशो जनेशानि स्वाहा हेयान्वस्य सोसानि स्वाहा तन्भावप्रविशानि स्वाहा सभावप्रविश स्वाहा तस्मै सहस्रसागे निवकाहं त्वयमृजे स्वाहा यदा प्रदतायन्ति यदा मासा अहर्जनम् एवं मां ब्रह्मचारिणः दातरायन्तु सर्वदा स्वाहा प्रतिकेशोऽसि प्रमावाहि प्रमाभद्यत्वा धूर्भुवस्सु हरिदिवाहेतास्ति व्याहृदयः तासामुखस्मैताञ्चलुप्ते माहासमस्य प्रवेदयते महैति तद्ब्रह्म स आत्मा अङ्गान्य
आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा अग्निः भुवैति वायुः सुवरित्यादित्यः वायुरिच्चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिगुंसि महीयन्ते भूरिति वारुषः भुवैति सामानि सुवरिति यजोगुंसि महीयति ब्रह्म ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भुवैत्यपानः सुवरिति व्यानः महीयत्यन्नो अन्नेन वाव सर्वे प्राणा महीयन्ते तावा येदा सहस्रस्सदुत्ता सहस्रस्सहस्रो व्याहृतयः कायो वेद स वेद ब्रह्म तस्मै देवा परिमावहन्ति तययशोऽन्तर्हृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अनन्तरेण चातुर्ये एषस्तनैवावलम्बते सेन्द्रयोनिः यत्रासौ केशान्तो विवर्तते योगशीर्षभागे भूरित्यग्नौ प्रतिष्ठति सुवैति वायो सुवैत्यादित्ये महैति ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति मनसस्पतिं वाक्पतिः चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्म सत्यात्मः प्राणायामं मन आनन्दं शान्तिसमृद्धममृतम् इति प्राचीनयोग्यो वास्व पृथिव्यन्तरिक्षं ज्योतिषो वान्तरदिशाः अग्निर्वायुरादित्यः चन्द्रमा नक्षत्राणि आपवोषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अदाध्यात्मम् प्राणो ज्ञानो मान उदानः समानः चक्षुश्रोत्रं मनो वाक् स्वसर्वमागुं सकृत्स्नावास्ति मज्जा एतदधिकाय शिरवोतते पान्तं पायितगुं सर्वं पान्तेनैव पान्तकृस्पृणोतीति ओमिति ब्रह्म ओमिति यगुं सर्वम् ओमित्येतदनुगृह्यस्मवाभ्यो श्रावयेत्याश्रावयन्ति ओमिति सामानि गायन्ति ओमिति शस्त्राणि सपुंसन्ति ओमित्यद्वर्युप्रतिगृहं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसूति ओमिति अग्निहोत्रमनुजानाति ओमिति ब्राह्मणप्रभन्नः ब्रह्मोपाप्नोति ब्रह्मैवोपाप्नोति कृतं च स्वाध्यायः प्रवचने च स्वाध्यायः प्रवचने च तपश्च स्वाध्यायः प्रवचने च तमश्च स्वाध्यायः प्रवचने च समश्च स्वाध्यायः प्रवचने च अग्नेश्च स्वाध्यायः प्रवचने च अग्निहोत्रं च स्वाध्यायः प्रवचने च अतिथयश्च स्वाध्यायः प्रवचने च मानुषं च स्वाध्यायः प्रवचने च प्रजापतिश्च स्वाध्यायः प्रवचने च प्रजनश्च स्वाध्यायः प्रवचने च प्रजातिश्च स्वाध्यायः प्रवचने च सत्यपि सत्यवसाराधीतरः तपैति तपोदित्यपौरुषेः स्वाध्यायः प्रवचने ये वेदिनाको मौद्गल्यः तद्धितमः अहं वृक्षस्य देहिवः ईति कृष्णं देहिवः ऊर्ध्वभवित्रो वाजिनीव स्मृतमस्मि गृह्णयं सवत्ससं सुवेदा अमृतोक्षितः इति कृसर्गो वेदानुवचनम् वेदमनुसास्ति सत्यं वद धर्मं च स्वाध्यायान्
प्रमदितव्यं धर्मान्न प्रमदितव्यं कुशलान्न प्रमदितव्यं ऊर्ध्वैन प्रमदितव्यं स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यं देववृत्तिकार्याभ्यान्न प्रमदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवत्यानि धर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकं सुचरितानि तानि त्रयोवास्यानि नो इतराणि एके शास्त्रश्रेया पुंसो ब्राह्मणाः तेषां त्वयासनेन प्रश्वलितव्यं श्रद्धया ध्येयम् अश्रद्धया ध्येयं श्रिया ध्येयं प्रिया ध्येयं श्रिया ध्येयं संहिता ध्येयम् अतएव कर्म विचिकित्सा भावृत्य विचिकित्सा स्यात् एतत्र ब्राह्मणाः सम्मर्षिणः युक्ताः अयुक्ताः अनुक्षा धर्मकामास्युः यथा ते वर्धेरन् तथा वर्धेताः एकाप्याज्ञादेशो एतत्र ब्राह्मणाः सम्मर्षिणः युक्ताः युक्ताः अनुक्षा धर्मकामास्युः यथा तेषु वर्धेरन् तथा तेषु वर्धेताः एष आदेशः एष उपदेशः एषा वेदोपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवमुपैतवाक्यम् सन्नो मित्रः संवर्णः सन्नो भवत्पर्यमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं ऋतवादिशं सत्यमवादिशं तन्माभावीत् तद्वक्तारभावीत् आवीर्मा आवीर्वक्तारम् ॐ शान्ति शान्ति शान्तिः सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः ब्रह्मविदाप्नोति पराम् तदेषा युक्ता सत्यं ज्ञानमनन्तं ब्रह्म यो वेदलितं गुहायां परमेभ्यो मन् सोऽस्मृते सर्वान् कामान् सः ब्रह्मणा विभज्यते तस्मात् एतस्मादात्मन आकाशसम्भूतः आकाशात् वायुः वायोरग्निः अग्नेरापः अस्य पृथिवी पृथिव्या ओषधयः ओषधीभ्योऽन्नो अन्नात् पुरुषः समायेष पुरुषोऽन्नरसमयः तस्यैव शिरः अयं दक्षिणः पक्षः अयमुत्तरः पक्षः अयमात्मा इदमुक्षं प्रतिष्ठा तथेष श्लोको भवति अन्नात्वै प्रजा प्रजायन्ते याकाश्च पृथिवीरुक्षिताः अधो अन्ये नैव जीवन्ति अदैनदभियङ्कन्तकः अन्नगुंहिभूतानां ज्येष्ठाः तस्मात् सर्वौषधमुच्यते सर्वं वैदेनमाप्नुवन्ति ये अन्नं ब्रह्मोपासते अन्नगुंहिभूतानां ज्येष्ठाः तस्मात् सर्वौषधमुच्यते अन्नात् भूतानि जायन्ते जातान्यन्येन वर्धन्ते अत्यदेकितभूतानि तस्मादन्नं तदुच्यते इति तस्मात् एतस्मादन्नरसमयात् अन्योऽन्तरात्मा प्राणमयः तेनैष पूर्णः सवायेष पुरुषविद एव तस्य पुरुषविदता अन्यः पुरुषविदः तस्य प्राण एव
दक्षिणः पक्षः अपान उत्तरः पक्षः आकाशः आत्मा पृथिवी तुच्छं प्रतिष्ठा तदप्येष श्लोको भवति प्राणं देवा अनुप्राणन्ति मनुष्याः पदवर्तये प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते सर्वमेव आयुर्यन्ति ये प्राणं ब्रह्मोपासते प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते इति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्मात् पाये तस्मात् प्राणमयात् अन्योऽन्तः आत्मा रोमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविदताम् अन्वयं पुरुषविदः तस्य यजुरेव शिरः दक्षिणः पक्षः सामोत्तरः पक्षः आदेशः आत्मा अतर्वाण्येव सौच्छं प्रतिष्ठा तदभ्येष श्लोको भवति यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न विभेदि कदा सनेति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्मात् पाये तस्मात् मनोमयात् अन्योऽन्तः आत्मा ज्ञानमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविदताम् अन्वयं पुरुषविदः तस्य सत्रैव शिरः उदं दक्षिणः पक्षः सत्यमुत्तरः पक्षः योग आत्मा महपुरुषं प्रतिष्ठा तदभ्येष श्लोको भवति विज्ञानं यज्ञं दरुदे कर्माणि दर्शेऽपि सः विज्ञानं देवासने ब्रह्मज्येष्ठमुपासते विज्ञानं ब्रह्मज्येष्ठेन तस्मात् न प्रमाद्यति शरीरे वाङ्मनो हित्वा सर्वान् कामान् समश्नुत इति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्मात् पाये तस्मात् विज्ञानमयात् अन्योऽन्तः आत्मा तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविदताम् अन्वयः पुरुषविदः तस्य प्रियमेव शिरः मोदो दक्षिणः पक्षः प्रमोद उत्तरः पक्षः आनन्द आत्मा ब्रह्मपुच्छं प्रतिष्ठा तदभ्येष श्लोको भवति असन्देव स भवति असद्ब्रह्मेति वेदसेत् असति ब्रह्मेति चेत् सन्दभेदं ततो विदुर्ति तस्यैष एव शारीर आत्मा यः पूर्वस्य अपोलोनुप्रकटः उदा विद्वान् लोकं प्रेत्य कच्छन विगच्छति आहो विद्वान् लोकं प्रेत्य कच्चित् समस्तुता बहुश्यां प्रजायेति सदमत्तत्वा इदं सर्वमसि जगः यदिदं किञ्च तत्सृष्टा तदेवानुप्राविशते तदनुप्रविश्य सच्चते यदिदं किञ्च तत्सत्यमिच्छा सत्पदे तदभ्येष श्लोको भवति असत्पायिदमग्रासीत् ततो वै सदजायत तदात्मानस्वयमभूत् तस्मात् तत्सुकृतमुच्यते इति यद्वै तत्सुकृतम् असो वै सः रसगुह्ये वायमात्मानन्दी भवति रोह्ये वाण्यात् ययेष आकाश आनन्दो न स्यात् येष ज्ञानमयादि यदा केवलैष येरस्मिन् दस्तेनान्ये भवति तदेव वयं विदुषो मन्वानस्य तदभ्येषो भवति द्विषास्मा भवति द्विषो वेदि शून्यः द्विषास्मार्गिशेनश्च मृत्युर्नावविव
वा पुंसा भवति युवास्यात् युवाध्यायः आसित्यो घनिष्ठो बलिष्ठः तस्येयं पृथिवी सर्व